हरि ओम्। नमो देवी महामाये विश्वोत्पत्तिकरे शिवे निर्गुणे सर्वभूतेशी मादशङ्करकामदे त्वं भूमिः सर्वभूतानां प्राणः प्राणवतां दधा धी श्रीः कान्तिः क्षमा शान्तिः श्रद्धा मेधा धृतिः स्मृतिः त्वमुद्गीधेऽर्धमात्रासि गायत्री व्याहृदिस्तथा जयाज विजया धात्री लज्जा कीर्तिस्पृहादया त्वां संस्तुमोऽम्ब भुवनत्रय संविधानदक्षां दयारसयुतां जननीं जनानां विद्यां शिवां सकललोकहितां वरेण्यां वाग्बीजवासनिपुणां भवनाशकर्त्रीं ब्रह्माहरशौरिसहस्रनेत्रवाग्वह्निसूर्या भुवनाधिनादाः ते त्वत्कृताः सन्ति तदो न मुख्याः माता यतस्त्वं स्थिरजङ्गमानाम् सकलभुवनमेतत्कर्तुकामाय दात्वं सृजसि जननि देवान् विष्णुरुद्राजमुख्यान् स्थितिलयजननं तैः कारयस्येकरूपा न खलु तव कथञ्चिद्देवि संसारलेशः न ते रूपं वेत्तुं सकलभुवने कोऽपि निपुणो न नाम्नां संख्याते कथितुमिह योग्योऽस्ति पुरुषः यदल्पं कीलालं कलयितुमशक्तः सदु नरः कथं पारावारा कलनचतुर स्यादृतमतिः न देवानां मध्ये भगवति तवानन्दविभवं विजानात्येकोऽपि त्वमिह भुवनैकासि जननी कथं मिथ्या विश्वं सकलमपि चैकारजयसि प्रमाणं ते तस्मिन् निगमवचनं देवि विहितम् निरीहैवासि त्वं निखिलजगतां कारणमहो चरित्रं ते चित्रं भगवति मनो नो व्यथयति कथं कारं वाच्यः सकलनिगमा गोचरगुणः प्रभावः स्वं यस्मात् स्वयमपि न जानासि परमम् न किं जानासि त्वं जननि मधुजिन्मौलिपतनं शिवे किं वा ज्ञात्वा विविदिशसि शक्तिं मधुजिदः हरे किं वा मादर्दुरितत अतिरेषा बलवती भवत्याः पादाब्जे भजननिपुणे क्वास्ति दुरितम् न किं जानासि त्वं जननि मधुजिन्मौलिपतनं शिवे किं वा ज्ञात्वा विविदिशसि शक्तिं मधुजिदः हरे किं वा मादर्दुरितततिरेषा बलवती भवत्याः पादाब्जे भजननिपुणे क्वास्ति दुरितम् उपेक्षा का चेयं तव सुरसमूहेदि विषमा हरेर्मुग्धो नाशो मदमिह महाश्चर्यजनकं महद्दुःखं मादस्त्वमसि जननच्छेदकुशला न जानीमो मौलेर्विघटनविलम्बः कथमभूत् ज्ञात्वा दोषं सकलसुरतापादिदं देवी चित्ते किं वा विष्णावमरजनितं दुष्कृतं पातितं ते ज्ञात्वा दोषं सकलसुरतापादिदं देवि चित्ते किं वा विष्णोवमरजनितं दुष्कृतं पातितं ते विष्णोर्वा किं समरजनितः कोऽपि गर्वोऽतिवेगात् चेत्तुं मादस्तव विलसितं नैव विद्मोऽत्र भावम् किं वा दैत्यैः समरविदितैः तीर्थदेशे सुरम्ये घोरं दत्त्वा भगवति वरं लब्धवद्भिर्भवत्या अन्तर्धानं व्यतितमधुना विष्णुशीर्षं भवानी द्रष्टुं किं वा विगतशिरसं वासुदेवं विनोदः सिन्धोः पुत्र्या रोषिता किं त्वमाद्ये कस्मादेनां प्रेक्षसेनादहीनां छन्दव्यस्ते सांशजातापराधो युत्थाप्यैनं मोदितां तां कुरुक्ष एते सुरास्त्वां सततं नमन्ति कार्येषु मुख्याः प्रथितप्रभावाः शोकार्णवात्तारय देवि देवान् उत्थाप्य देवं सकलाधिनाथम् मूर्धागतः क्वाम्ब हरेर्न विद्मो नान्योऽस्त्युपायः खलु जीवनेद्य यथा सुधा जीवनकर्मदक्षा तथा जगज्जीवितदासि देवी मूर्धागतः क्वाम्ब हरेर्न विद्मो नान्योऽस्त्युपायः खलु जीवनेद्य यथा सुधा जीवनकर्मदक्षा तथा जगज्जीवितदासि देवी। हरि ओम्। श्री महादेव्यै नमः।